नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषु धिमते च नमस्तीक्ष्णे च वेशाय नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीत्याय च नमः सूद्याय सरस्याय च नमो नाद्याय च वैशन्त नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेढ्याय च ईद्रियाय च तप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कर मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्य नमः पार्याय च वार्याय च नमः प्रकरणाय चोत्तरणाय च नमः आचार्याय च लाक्य नमः षष्ठ्याय च फेन्याय च नमस्य गत्याय च प्रवाक्याय च नमः हिरण्याय च प्रभक्ष्याय च नमः किंशिराय च क्षयणाय च नमः कपर्दिने च गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च नमः काट्याय च गह्वरेष्ठाय च नमो प्रदय्याय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय नमः सृष्ट्याय च हरित्याय च नमो लोप्याय च लप्त्याय च नमः ऊर्जाय च शूर्याय नमः पर्ण्याय च पर्णसत्याय च नमोपगुरमाणाय च अभिघ्नते च नमः आख्यजते च प्रख्यजते च नमो वक्किरितेभ्यो देवानागो हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विजन्वत्तेभ्यो नमः आनिर्हतेभ्यो नमः आनीवत्केभ्यः प्रापे अन्धदत्तते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चनामते याते रुद्रशिवा तनुः शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तपसे कवर्धिने क्षयद्वीराय प्रभरामहे मतिम् शमशद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्पृधि क्षयद्वीराय नमसा विधेमते यच्छञ्चयाश्च मनुरायजे पिता तदस्यामतव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितम् मानो वदेः पितरं मोत मातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतनजे मान आयुषिमानो गोषुमानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षाजनो अधिच देव ब्रोह्यधाजनः शर्म यच्छद्विपरुहाः स्तुहि श्रुतङ्गर्तसधञ्जुवानं मृगन्न भेपुहतृमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतुर्वृणक्तु परित्वेटस्य दुर्मतिरघायोः अवस्थिरा मघवद्भ्यस्तनुष्वमेध्वस्तोकायतनयाय मृडय मेढुष्टमशिवतमशिवो नः सुमना भव हरमे वृक्ष आयुधं निधाय कृत्यं वसान आचरपिनाक बिभ्रदागहि विकिरदविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुहेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः ताशाबीशानो भगवः पराचीनामुखाकृधि सहस्रशो ये रुद्रा अधिभूम्याम् तेषागुं सहस्रयोजने वथन्वानि तन्मसि अस्मिन्महत्यर्नवेऽन्तरिक्षे भव अधि
नीलग्रीवाश्चिधिकण्ठाः सर्वाधः क्षमाचराः नीलग्रीवाश्चिधिकण्ठा दिवगुं रुद्रा उपश्रिताः ये वृक्षेषु सस्पेञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिकाशः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथां पथि रक्षय ऐलवृथा यव्युधः ये तीर्थानि प्रचरन्ति श्रुकावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुंसहस्रयोजने वथन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातो तेभ्यो दश प्राचे दश दक्षिणा दश प्रदीचेर्दशोदीचेर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्ते यं विष्णो यश्च नो द्वेष्टितं वोजम्भे दधामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सुय ओषधीषु यो रुद्रो विश्वाभुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टुहयस्वधन्वा यो विश्वस्य क्षयति भेषजस्य यक्ष्वामहे सौ मनसाय रुद्रन्नमोभिर्देवमसुरन्दुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्शनः एते सहस्रमयुतं पाशामृत्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरशिरुद्रो मा विशान्तकः तेनान्येनाप्यायिष्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि शान्तिः शान्तिः शान्तिः।